अस्माकं प्रियाः महाविद्यालयीयाः छात्राः महाविद्यालयीयाः सहकर्मिणः अग्रजाश्च भवतां समेषां संस्कृतदिवसस्य रक्षाबन्धनपर्वणः च हार्दिकी शुभकामना। अद्य वयं सर्वे संस्कृतदिवसम् आमन्यते। संस्कृतदिवसे केचित् विचाराः सन्ति, तं विचारम् अवश्यमेव ध्यातव्यमस्ति। अहं बारं उच्यते यद् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा तथा च सा प्रथमा संस्कृतिर्विश्ववारा भवति। का सा संस्कृतिः या विश्ववारा अस्ति? का सा संस्कृतिः या भारतस्य प्रतिष्ठा अस्ति? यस्यां संस्कृतौ भारतस्य प्रतिष्ठा निहिता वर्तते, तथा च सा संस्कृति कस्य आश्रयीभूता अस्ति? यदि अस्मिन् वाक्ये उपरि विचारं कुर्मः तर्हि वाक्यं मिलति संस्कृतिः संस्कृताश्रया भवति। अस्माकं या भारतीया संस्कृतिः अस्ति, या विश्ववारा संस्कृतिः अस्ति, सा विश्ववारा भारतीया प्रतिष्ठा संस्कृतिः संस्कृताश्रया अस्ति। तर्हि संस्कृतम् आश्रयी भूत्वा या संस्कृताश्रया भारतीया प्रतिष्ठा संस्कृतिः अस्ति, सा संस्कृतिः का अस्ति? अयं प्रश्नः अस्ति। संस्कृतेः विषये संस्क्रियते अनया सा संस्कृतिः इति परिभाषा प्राप्ता भवति। मनसः अस्याः संस्कृतेः संस्कारसम्पन्नतायाः शुद्धेः वा अनेके उपायाः संस्कृतवाङ्मये निरूपिताः सन्ति। ते उपायाः सर्वे एव संस्कृतेः अङ्गानि भवन्ति। ततः तेषां संस्कृतिः इति सामूहिकरूपेण नाम दातुं शक्यते, तथा च तन्नाम सार्थकत्वमपि भजति। संस्कृताश्रया इत्यस्य कः अभिप्रायः? यदि संस्कृतिः संस्कृताश्रया एव भवति तर्हि संस्कृताश्रया इत्यस्य कः अभिप्रायः भवति? संस्कृतम् आश्रयो यस्याः सा संस्कृताश्रया भवति, इदं संक्षेपेण वक्तुं शक्यते। अस्माकं संस्कृतिः सामान्यतः समस्ते एव संस्कृतवाङ्मये, विशेषतश्च वेदेषु, स्मृतिषु, पुराणेषु, रामायणेषु, महाभारतेषु, दर्शनग्रन्थेषु, वेदांगेषु, सर्वेषु शास्त्रेषु प्रकटितस्वरूपा, प्रकाशिततत्त्वा च वर्तते। एवं एतस्याः संस्कृतेः स्वरूपपरिचेतुम् आधारभूतस्य संस्कृतवाङ्मयस्य परिचयः, तस्य गभीराध्ययनं, तस्य चिन्तनं च सर्वथा अपेक्षितं वर्तते। विविधस्य अस्य संस्कृताश्रयवाङ्मयस्य संस्कृतस्य प्रतिपाद्यविषकलेनैव अस्माकं
संस्कृतेः आधारभूततत्त्वानाम् अवबोधः कर्तुं शक्यते। इयं भारतीया संस्कृतिः या संस्कृतिः संस्कृताश्रया अस्ति सा धर्मैकप्राणा अस्ति। धर्म एव एतस्याः संस्कृतेः मुख्यं तत्त्वम् अस्ति। तथा च धर्मश्च अयं श्रुति स्मृति उक्ताचाररूपः अस्ति। अस्मिन् सम्बन्धे संस्कृति सम्बन्धे भगवता मनुनापि मनुस्मृतौ प्रतिपादितम् आचारः परमो धर्मः श्रुत्युक्तः स्मार्त एव च वेदस्मृतिः सदाचारः स्वस्य च प्रियमात्मनः एतच्चतुर्विधं प्राहुः साक्षात् धर्मस्य लक्षणम्। धर्मलक्षणम् अस्यां प्रमाणमस्ति। वेदस्मृत्यादयः धर्मे प्रमाणम्। तैश्च प्रतिपादित आचार एव धर्म अस्ति। अयम् आचारः कः इति सम्बन्धे धर्माख्यः मनुना मनुस्मृतौ प्रोक्तम् यद् जीवात्मनः वैजिकगार्भिकोभयदोषपरिहारद्वारा आत्मशोधनकुर्वतीना व्रत यज्ञ होमादिक्रियाणाम् अभिधानेनैव दत्तम्। स्वाध्यायेन व्रतैर्होमैस्त्रैविध्येनेज्यया श्रुतैः महायज्ञैश्च यज्ञैश्च ब्राह्मीया क्रियते तनु। मनुस्मृतेः टीकायाम् अस्य अर्थं कुर्वता कुल्लूकभट्टेन उक्तं स्वाध्यायेन वेदाध्ययनं व्रतैः मधुमासादिवर्जनं होमैः सावित्रैश्च होमसायं प्रातर्होमश्च इज्यादेवर्षिपितृतर्पणादि सुतैर्धर्मपरिणीताया भार्यायाः पुत्राद्युत्पादनं महायज्ञैः पंचमहायज्ञादि यज्ञैश्च ज्योतिष्टोमादि गृहीतम्। एते सर्वे परमो धर्मः सन्ति। अनेन इदं स्पष्टं भवति यत् अस्माकं या भारतीया संस्कृतिः अस्ति सा संस्कृतिः कियत् सारभूता अस्ति। भारतीय संस्कृतेः अन्येषु वैशिष्ट्येषु अभिधानयोग्यं संस्कृतवाङ्मये च प्रामुख्येन न पुण्येन च प्रतिपादितं वर्तते। सुखदुःखादिद्वन्द्वसहनं तप भवति इति शङ्कराचार्येण उक्तम्। अस्य इदं तात्पर्यं भवति यत् सुखदुःखे अविगणय्य ताभ्याम् अप्रभावित तयोः अविकलो भूत्वा धैर्यपूर्वकं लक्ष्यं प्राप्तये यः सततम् उद्योगः अभियोगश्च भवति तम् एव तपो नाम्ना अभिधीयते। मनीषिवर्येण मनुना अपि अस्मिन् सम्बन्धे उक्तं यद्दुस्तरं यद्दुरापं यद्दुर्गं यच्च दुष्करं सर्वं तत् तपसा साध्यं तपो हि दुरतिक्रमम्। अनेन प्रकारेण अस्माकं भारतीया संस्कृतौ बहुविधा चर्चा भारतीय संस्कृतेः अस्ति। भारतीय संस्कृतौ दानस्यापि महती प्रतिष्ठायाः चर्चा अस्ति। दानमेव मानवजीवनस्य आधारभूतमस्ति। बृहदारण्यके प्रजापतिस्तत्पुत्राणां च मध्ये एतद्विषयसंवादं स्पष्टरूपेण तत्र उक्तमस्ति। अनेन इदं स्पष्टं भवति यत् अस्माकं या भारतीया संस्कृतिः अस्ति सा संस्कृतिः
संस्कृताश्रया अस्ति, तथा च संस्कृतिः संस्कृतवाङ्मयम् आश्रित्य परस्परम् अनुस्यूतरूपेण ओतप्रोतं वर्तते। एवम् अस्माकं संस्कृतिः संस्कृते प्रतिष्ठिता अस्ति, संस्कृतवाङ्मये च पल्लविता अस्ति। अतः अस्याः भारतीया संस्कृतेः वास्तविकं ज्ञानं संस्कृतवाङ्मयस्य अनुशीलनं विना सर्वथा असंभवं दुष्करं च प्रतिभाति। अतः संस्कृतिः संस्कृताश्रया एव अस्ति, संस्कृतिः संस्कृताश्रया एव भवति, इदं तथ्यं मम पुरतः स्पष्टमेव भवति। यतः संस्कृतेः यदि ज्ञानस्य इच्छा अस्ति, जिज्ञासा अस्ति, यत् भारतीया संस्कृतिः कीदृशी अस्ति, भारतीयायां संस्कृतौ किं किं निहितम् अस्ति, कस्य कस्य तथ्यञ्च तत्र स्पष्टताम् आगच्छति, तर्हि भारतीया संस्कृतेः ज्ञानाय संस्कृतस्य ज्ञानम् अत्यावश्यकम् अस्ति। एवमेव वदितुं शक्यते यत् संस्कृतं न केवलम् एका भाषा अस्ति, अपितु संस्कृतं भारतीयानां कृते एकं विशिष्टं जीवनमपि अस्ति। यतोहि तस्यां संस्कृतभाषायां सम्पूर्णा भारतीया पद्धतिः निहिता अस्ति। यस्मिन् पद्धतौ ते भारतीयाः सम्पूर्णं जीवनं यापनं च यापयति। धन्यवादाः। एकवारं पुनः सर्वेषां कृते संस्कृतदिवसस्य हार्दिकी शुभकामना शुभाशयाञ्च दत्त्वा अहं पुनः अग्रिमे दिवसे संस्कृतस्य आधारभूतं शीर्षकम् आदाय उपस्थितो भविष्यामि। तावत्पर्यन्तं विरमामि। धन्यवादाः।